श्री गणेशाय नमः ॐ गणपतये नमः ॐ श्रीविघ्नेश्वराष्टकम् हङ्काररूपिणं वन्दे विघ्नेश्वरमहाप्रभुं शिवशक्तितनूजं तं देवासुरनमस्कृतम् आनन्दकाननानन्दं नन्दिनन्दननन्दनम् नन्दिनीनन्दनं वन्दे नन्दानन्दनिनादिनं मूलाधारस्थितं नित्यम् आदिपूज्यं विनायकं चुण्डादण्डेन दंदे दण्डेशं वन्दामिनन्दिपूजितं चतुर्थ्यामवतीर्णं तं चतुर्वर्गफलप्रदम् चतुष्षष्टिकलापूर्णं नमामि श्रीविनायकम् अष्टाभिर्मूर्तिभिर्दक्षम् अष्टकष्टनिवारकं दुष्टदैत्यान्तकं वन्दे सिद्धिबुद्धिगजाननं श्रीकुमाराग्रजं नौमि कुलिशंकुशधारिणम् सुदर्शनं मुखे यस्य तं वन्दे विष्णुवल्लभम् <coughs> व्यासोक्तभारतं काव्यं स्वदन्तेना लिखच्छिवः एकदन्तं भजामित्वां शोर्पकर्णं गणेश्वरम् त्रिनेत्रं सर्वान्तर्यामिनं हरम् रामकृष्णातिभिः पूज्यम् अखण्डमद्वयं भजे अखण्डानन्दगिर्याख्य स्वामिनेरितमष्टकम् अखण्डानन्दगिर्याख्य स्वामिनेरितमिष्टदम् श्रीगणेशाष्टकं भक्त्या पठनाद् भुक्तिमुक्तिदम् इति श्रीगणेश्वराष्टकं सम्पूर्णं श्रीविघ्नेश्वराष्टकं श्री सम्पूर्णम् ओ गं गणपतये नमः ॐ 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 जय जय गणेश भगवान् कु नमः पार्वती पतये हर हर महादेव